ईपीजी कार्यशालायाम् अहं भवतां समेषां स्वागतं व्याहरामि। अहमस्मि राजकुमारमिश्रः। अहं राष्ट्रीयसंस्कृतसंस्थानेन सञ्चालिते हरियाणासंस्कृतविद्यापीठे आदर्शमहाविद्यालये सहायकाचार्यपदे कार्यरतोऽस्मि। अहं भवतां समेषां काव्यप्रकाशस्य द्वितीयोल्लासस्य पाठं पाठयामि। भवन्तः तावत् प्रथमे उल्लासे मम्मटस्य काव्यलक्षणं पठितवन्तः। मम्मटस्य काव्यलक्षणम् आसीत् तददोषौ शब्दार्थौ सगुणा वर्णङ्कृति पुनः क्वापि। अत्र शब्दार्थौ इति यत् पदं वर्तते तत् विशेष्यं वर्तते। पुनश्च सगुणौ अदोषौ अनलङ्कृति इमानि त्रीणि पदानि विशेषणभूतानि वर्तन्ते। अतः सर्वप्रथमं विशेष्यं किं वर्तते काव्यस्य? शब्दार्थौ। तर्हि अस्मिन् प्रवर्तमाने द्वितीयोल्लासे शब्दार्थयोः स्वरूपं मम्मटः तावत् निश्चयं करोति। कस्य शब्दः अर्थस्य कः? तर्हि मम्मटः साम्प्रतं शब्दस्य प्रकारत्रयं व्याख्याति। सः कथयति यत् वाचकः शब्दः भवति, लाक्षणिकः शब्दः भवति, व्यञ्जकः शब्दश्च भवति। इत्थमेव यदि प्रकारत्रयस्य शब्दाः वर्तन्ते तर्हि एतेषां शब्दानां तावत् अर्थाः अपि भवन्ति। सर्वप्रथमं यः वाचकः शब्दः वर्तते तस्य अर्थः वाच्यो भवति। पुनश्च यः लाक्षणिकः शब्दः वर्तते तस्य अर्थः लक्ष्यो भवति। व्यञ्जकः यः शब्दः वर्तते यो हि तृतीयः वर्तते तस्य अर्थः व्यङ्ग्यः भवति। इत्थं त्रयाणां शब्दानां त्रयः अर्थाः अपि भवन्ति वाच्य लक्ष्य व्यङ्ग्यरूपाः। तर्हि शब्दान् ज्ञात्वा अर्थांश्च ज्ञात्वा भवन्तः अभिहितान् वादम् अपि प्रस्तूयमानपाठेन ज्ञास्यन्ति, अन्विताभिधानम् अपि ज्ञास्यन्ति। पुनश्च इमे ये अर्थप्रकाराः वर्तन्ते वाच्य लक्ष्य व्यङ्ग्यरूपाः एतेषाम् अर्थानामपि व्यञ्जकता भवति। अर्थात् यः वाच्यो अर्थः भवति तस्मिन् वाच्यार्थेपि तावत् व्यङ्ग्यता भवति। पुनश्च यः लक्ष्यः वर्तते तस्मिन् लक्ष्यार्थेपि व्यञ्जकता भवति। पुनश्च यः व्यङ्ग्यार्थः वर्तते तर्हि व्यङ्ग्यस्यापि व्यञ्जकता भवति। तर्हि प्रस्तूयमानपाठेन एतेषामपि ज्ञानं भवन्तः करिष्यन्ति। आचार्य मम्मटः काव्यलक्षणगत शब्दार्थौ इत्यस्य पदस्य विवेचनं कर्तुं क्रमशः शब्दस्य प्रकारं प्रकटयन् आह स्याद्वाचको लाक्षणिकः शब्दोऽत्र व्यञ्जकस्त्रिधा। अर्थात् शब्दः वाचकभेदेन लाक्षणिकभेदेन व्यञ्जकभेदेन त्रिविधो भवति। शब्दनिरूपककारिकायां प्राप्तस्य अत्र इति पदस्य इदमेव तात्पर्यं यत् साहित्यशास्त्रम् अतिरिच्य शास्त्रान्तरे व्यञ्जकः शब्दो न मन्यते। किं वा वैशेषिकशास्त्रे व्यञ्जकशब्दस्य नामापि न श्रूयते। अतः अत्रेति पदस्य काव्ये इत्यर्थो मन्यते। अन्यस्मिन् शास्त्रे कामं त्रिप्रकारकाः शब्दाः न स्युः, किन्तु साहित्ये तु शब्दाः त्रिविधा भवन्ति। साहित्ये चमत्कारवशात् सहृदये हृदये आनन्दधारा प्रवह्यते कविभिः। स च चमत्कारो व्यञ्जकशब्दाधीनः। अतः तस्य निरूपणं प्रधानरूपेण काव्यशास्त्रमर्मज्ञैः कृतं वर्तते। कथितमपि केनापि आचार्येण शक्तिं भजन्ति सरलाः लक्षणां चतुरा जनाः व्यञ्जनां नर्ममर्मज्ञाः कवयः कमना जनाः। एतेन लोके सरलचतुर्नर्ममर्मज्ञा भेदेन त्रिविधाः जनाः शब्दप्रयोक्तारो भवन्ति इति निश्चितम्। ये जनाः सरला भवन्ति ते केवलं शक्तिम् अर्थात् अभिधावृत्तिम् आश्रित्य स्वशब्दव्यवहारं कुर्वन्ति। ये सरलजनेभ्यः चतुराः जनाः भवन्ति ते तावत् लक्षणायाः व्यवहारं कुर्वन्ति, अर्थात् ते लक्षणां वृत्तिम् आश्रयन्ति। पुनश्च ये नर्ममर्मज्ञाः भवन्ति सर्वमपि ज्ञातुं ये समर्थाः वर्तन्ते ते व्यञ्जनां वृत्तिं स्वीकुर्वन्ति। अतः साहित्यशास्त्रे चमत्कारः व्यञ्जनया वृत्त्या एव आगच्छति। अतः अत्र साहित्यशास्त्रे एतस्याः व्यञ्जनावृत्तेः महिमा प्रथते। पुनश्च शब्दस्य
वैशिष्ट्यं नीलकंठ दीक्षित नामकः आचार्योऽपि प्रकटयति। यानेव शब्दान् वयमालपामो यानेव चार्थान् वयमुल्लिखामः तेनैव विन्यासविदग्धरीत्या सम्मोहयन्ते कवयो जगन्ति। अत एतेन शब्दानां महत्त्वं सूच्यते। एतेन वर्णनेन शब्दानां महत्त्वमपि सूचितं भवति भवतां पुरस्तात्। अत इदानीं पुनः शब्दप्रकारोपरि वयं दृष्टिपातं कुर्मः। अभिधायाः शब्दः वाचको भवति, लक्षणायाः शब्दः लाक्षणिको भवति, व्यञ्जनायाः शब्दः व्यञ्जको भवति। अतः एतेषां भिन्नभिन्नानां शब्दानां प्रकारनिरूपणं प्रचलति पाठेऽस्मिन्। एतेषु त्रिप्रकारक वाचक लाक्षणिक व्यञ्जक शब्देषु वाचकः शब्दः सर्वप्रथमं प्रयुक्तो भवति। एतस्य इदमेव तात्पर्यं यत् वाचक शब्दो मुख्यार्थो भवति, लाक्षणिकः शब्दो वाचक शब्दोपरि आश्रितः तिष्ठति। अतो वाचक शब्दानन्तरं लाक्षणिक शब्दः स्थानं लभते। व्यञ्जक शब्दश्च एतयोः द्वयोः वाचक लाक्षणिकयोः अपेक्षां धत्ते। अतः सः अन्तिमे गण्यते काव्यशास्त्रविशारदैः। अत्र विशेषरूपेण इदं ध्यातव्यं यत् शब्दस्य अयं त्रिप्रकारको विभागः वस्तुतः शब्दस्य न प्रत्युत शब्दस्य उपाधेः वर्तते। अर्थात् कोऽपि शब्दः वाचकोऽपि भवितुमर्हति, लाक्षणिकोऽपि भवितुमर्हति, व्यञ्जकोऽपि भवितुमर्हति। साहित्यशास्त्रे इदं निश्चितं नास्ति यत् अयं शब्दः केवलं वाचकः वर्तते, अयं शब्दः केवलं लाक्षणिकः वर्तते, अयं शब्दः केवलं व्यञ्जकः वर्तते। उपाधिभेदेन शब्दस्य प्रकारे भेदः आगच्छति। इत्थं शब्दस्य प्रकारत्रयं व्याख्याय मम्मटः साम्प्रतं अर्थस्य अपि विचारं करोति। अर्थानां प्रकारं सः निरूपयति। वाच्यादयस्तदर्थाः स्युः। तदर्थाः इत्युक्ते तेषां वाचक लाक्षणिक व्यञ्जक शब्दानाम् अर्थाः वाच्यादयः स्युः। कारिकास्थ आदिपदेन लक्ष्य व्यङ्ग्यो गृह्येते। अर्थात् वाचकः शब्दः तस्यार्थः वाच्यो भवति, लाक्षणिको शब्दः यः वर्तते तस्यार्थो लक्ष्यो भवति, व्यञ्जकः यः शब्दः तस्यार्थो व्यङ्ग्यो भवति। केषाञ्चन आचार्याणां मते तात्पर्यार्थोऽपि कश्चन शब्दप्रकारः वर्तते, वाच्यलक्ष्य व्यङ्ग्येभ्यः भिन्नः सः वर्तते। इदं हि मतं मीमांसकानां वर्तते। मीमांसकमतेषु तावत् तात्पर्यार्थोऽपि कश्चन अर्थः वर्तते, किन्तु अयं तात्पर्यार्थः कथं भवति इति ज्ञानाय वादद्वयस्य ज्ञानम् आवश्यकं प्रतिभाति। तौ वादौ स्तः अभिहितान्वयवादः अन्विताभिधानवादश्च। तत्र अभिहितान्वयवादस्य प्रवर्तकः प्रसिद्धो मीमांसकः कुमारिलभट्टः, तदनुयायी पार्थसारथी मिश्रादिवर्गो वर्तेते। एवमेव अन्विताभिधानवादस्य प्रवर्तकः प्रभाकरः, तदनुयायी वर्गश्च वर्तते। आचार्य मम्मटः तात्पर्यार्थम् अवबोधयितुं पूर्वम् अभिहितान्वयवादं स्थापयति स्वशैल्या। अभिहितान्वयवादस्य अभिप्रायोऽयं यत् पूर्वं पदेभ्यः पदार्थानां प्रतीतिर्जायते, तदनु पदार्थानां पारस्परिकः सम्बन्धः यो हि पदेभ्यः नोपस्थितः आसीत् सः सम्बन्धो वाक्यार्थमहिम्ना उपस्थितो भवति। अतः पदद्वारा पदार्थ अभिहितः किं वा अभिधाशक्ति महिम्ना बोधितो भवति। तदनु वक्तुः तात्पर्यानुसारं तस्य पारस्परिकः अन्वयः उताहो सम्बन्धः स्थाप्यते, यस्मात् वाक्यार्थः प्रतीयते। इत्थं वाक्यार्थबोधनाय अभिहितपदानाम् अन्वयस्वीकारकारणात् कुमारिलभट्टस्य सिद्धान्तोऽयम् अभिहितान्वयवादः कथ्यते। मतेऽस्मिन् पदार्थानां पारस्परिकः सम्बन्धः वक्तुः तात्पर्यानुसारं निर्णीतो भवति, अतोऽयं तात्पर्यार्थः कथ्यते। अयं हि तात्पर्यार्थः वाक्यार्थोऽपि कथ्यते। इत्थम् अभिहितान्वयवादः अत्यन्त सरलया सारांशरूपेण भवद्भिः अवगतः। इदानीम् अयमेव अभिहितान्वयवादः मम्मट निरूपणानुसारं विस्तृतरूपेण स्थाप्यते। वादमिमं स्थापयन् आचार्यो मम्मटो ब्रूते आकांक्षा योग्यता सन्निधिवशाद् वक्ष्यमाण स्वरूपाणां पदार्थानां समन्वये तात्पर्यार्थो विशेष वपुः अपदार्थोऽपि वाक्यार्थः समुल्लसतीति अभिहितान्वयवादीनां मतम्। मम्मटस्य वृत्तौ अस्यां कानिचन पदानि पारिभाषिकरूपाणि वर्तन्ते, यथा आकांक्षा पदं, योग्यता पदं, सन्निधिपदं च। अतः अभिहितान्वयवादम् अमुम् इतोपि भवन्तः सम्यक्तया अवगच्छेयुः इति धिया एतेषाम् आकांक्षा योग्यता सन्निधि रूपाणां पदानाम् अर्थः तावत् सरलरीत्या भवतां पुरस्तात् उपस्थाप्यते।
तत्र प्रथमः वर्तते आकांक्षा। आकांक्षा नाम श्रोतुः जिज्ञासा रूपः। श्रोतुर्जिज्ञासा रूपा नाम आकांक्षा। आचार्य विश्वनाथ एतस्याः आकांक्षायाः स्वरूपं किञ्चित् सरलरीत्या प्रस्तौति। सः कथयति आकांक्षा प्रतीति पर्यवसान विरह स च श्रोतुर्जिज्ञासा रूपः। निराकांक्षस्य वाक्यत्वे गौरस्वः पुरुषो हस्ति इत्यादीनामपि वाक्यत्वं स्यात्। अर्थात एकस्य पदस्य श्रवणानन्तरं वाक्यस्य अग्रिमस्य पदस्य श्रवणेच्छा बलीयसी या उत्पद्यते मानसे सैवास्ति आकांक्षा। निराकांक्षे पदे तावत् वाक्यत्वं न सम्पद्यते। यतो हि कोऽपि वदति गौः अश्वः पुरुषः हस्ति इति तावत् निरसं पदं वर्तते। अत्र आकांक्षा न तावत् जागृतं भवति। अतः आकांक्षा विरहत्वात् गौरस्वः पुरुषो हस्ति इति रूपेण पदानाम् उपस्थितौ अपि वाक्यत्वं न स्यात्। पुनश्च योग्यता। आचार्य विश्वनाथः तावत् योग्यता स्वरूपं निरूपयति। योग्यता पदार्थानां परस्पर संबंधे बाधाभावः। पदोक्चयस्य एतदभावेपि वाक्यत्वे वहिना सिञ्चति इत्याद्यपि वाक्यं स्यात्। अर्थात् पदानां परस्पर संबंधे बाधा भावो नाम योग्यता। यदि केवलं परस्पर विरोधीनि अनेकानि पदानि स्युः प्रयुक्तानि तर्हि तद्द्वारा वाक्यं भवितुं नार्हति। यतो हि वाक्यनिर्माणे पदानां परस्परम् अविरोधी क्रमः एव स्वीक्रियते पदवाक्यप्रमाणज्ञैः आचार्यैः। नो चेत् वहिना सिञ्चति इत्यस्मिन्नपि वाक्यत्वं स्यात्। यतो हि अत्रापि पदं वर्तते, पदसमूहः वाक्यं भवति। अत्र तावत् पदद्वयं वर्तते, अतः वाक्यं स्यात्। पदद्वयम् अत्र वर्तते, यथा वह्निना इति वह्नीभूतम् एकं पदं पुनः सिञ्चति इति क्रियाभूतम् एकं पदं। पदद्वयस्य सद्भावात् अत्र वाक्यं भवितुम् अर्हति। किन्तु अत्र एतस्मिन् वाक्ये अन्वये बाधा वर्तते। यतो हि वह्निना सिञ्चन क्रिया भवितुं नार्हति। सिंचन क्रिया जलेन भवितुम् अर्हति। अतः जलेन सिंचति एतादृशः पदसमूहः वाक्यं भवितुम् अर्हति। किन्तु वह्निना सिंचति एतादृशं पदं वाक्यं भवितुं नार्हति। यतो हि अत्र परस्पर संबंधे द्वयोः पदयोः परस्पर संबंधे बाधा वर्तते। किंच योग्यता नाम पदार्थानां परस्पर संबंधे बाधा भावः। अतः यावत् पर्यन्तं बाधा भवति परस्पर अन्वये पदानां तावत् पर्यन्तं स्थितानामपि पदानां वाक्यता नागच्छति। पुनश्च सन्निधिः वर्तते। सन्निधि पदमपि व्याख्यान सापेक्षं वर्तते। इदानीं विश्वनाथानुसारं सन्निधि स्वरूपं प्रस्तूयते। आसक्तिः बुद्ध्यविच्छेदः। बुद्धिविच्छेदेपि वाक्यत्वे इदानीम् उच्चरितस्य देवदत्तशब्दस्य दिनान्तरितोच्चारितेन गच्छतीति पदेन संगतिः स्यात्। अर्थात् यस्मिन् वाक्ये श्रुते बुद्धिः अग्रिमपदश्रवणात् न विरमति सः सन्निधि। नो चेत् इदानीं केनापि देवदत्तः इति पदं प्रयुज्य दिनानन्तरं तत्क्रिया गच्छतीति प्रोच्चार्येत तर्हि अस्यां दशायामपि वाक्यत्वं न स्यात्। तस्य भिन्न भिन्न कालोच्चारित पदसमूहस्य। किन्तु तत्र पदानां परस्पर सन्निधिः नास्ति। तत्र हि बुद्धिविच्छेदता वर्तते। अर्थात् बुद्धेः अक्रमिकता वर्तते। यत्र बुद्धेः क्रमिकता भवति तादृशेषु पदेषु वाक्यत्वं सम्भवति। किन्तु भिन्न भिन्न कालिकोच्चारित पदानां प्रयोगसत्वादपि वाक्यं भवितुं नार्हति। अद्य भवन्तः तावत् देवदत्तः इति पदम् उच्चारयन्ति, कालानन्तरेण भवन्तः गच्छति इति क्रियापदम् उच्चारयन्ति। अतः सत्स्वपि पदेषु अत्र वाक्यत्वं न सम्पद्यते। इदानीं भवतां समेषां पुरस्तात् अन्विताभिधानवादम् उपस्थापयामि। अयं शाब्दबोधस्य द्वितीयो वादो वर्तते, अन्विताभिधानवादः। एतस्य प्रतिपादकः प्रभाकरः तदनुयायी शालिकनाथ मिश्रश्च वर्तेते। प्रभाकर मते कुमारिलभट्टस्य यत् पूर्वं पदार्थाः उपस्थिताः भवन्ति तदनन्तरं तेषाम् अन्वयो जायते इति यः सिद्धान्तः सः न ज्ञायान्। प्रत्युत पूर्वतः एव अन्वितानां पदार्थानाम् अभिधया वृत्त्या बोधनं जायते। अस्मात् कारणात् सिद्धान्तोऽयम् अन्विताभिधानवादः कथ्यते। तन्मते पदार्थानाम् अन्वयः पूर्वतः एव सिद्धत्वात् तत्कारिका तात्पर्याख्या शक्ति अपि न उचिता। एतस्मिन् वादे स न तात्पर्यं गृह्णाति न च तदुत्थापिकां तात्पर्याख्यां शक्तिमेव। प्रभाकरः स्वं मतं समर्थयितुम् एकां युक्तिमपि ददाति। यत् पदेभ्यः यः पदार्थः उपस्थितो भवति सः संकेतग्रहानन्तरमेव
तत्संकेतस्य ग्रहणं व्यवहारात् जायते। यथा अबोधः पदपदार्थ ज्ञान रहितः शिशुः पितुः समक्षं तिष्ठति, पिता तत्रस्थमेव स्वज्येष्ठपुत्रं पिपासया कथयति जलमानय इति कथनानन्तरं सः ज्येष्ठः सुतः तद् आनेतुं गच्छति, किन्तु सः तत्रस्थः अबोधः शिशुः न जलं जानाति न वा आनय पदमेव। सः तत्रस्थः स्वज्येष्ठं भ्रातरं पितुः कार्यं साधयन्तं पश्यति। कालान्तरेण स पश्यति यत् ज्येष्ठो भ्राता जलं ददाति पित्रे। एतेन तस्य अबोधस्य शिशोः संस्कारः किञ्चित् वर्धते। कालेन स पिता पुनः ज्येष्ठपुत्रम् आदिशति लेखनीम् आनय। शिशुः सः इदानीमपि किञ्चित् न जानाति, किन्तु अधुना तस्य पुरः पूर्वं श्रुतस्य आनय इति पदस्य आवृत्तिर्जाता वर्तते। यतोहि पूर्वं सः जलमानय इति वाक्ये आनय पदं श्रुतवान् आसीत्। अधुना ज्येष्ठः पुत्रः लेखनीं ददाति। एतेन सः शिशुः पूर्वरूपेण ज्ञातवान् यत् आनय पदस्य आहरणरूपा क्रिया जलस्य अर्थः च पयः। लेखनी इत्यस्य अर्थः लेखन सहायक वस्तु। शिक्षणस्य अयं प्रकारः आवापोद्वाप क्रिया इति नाम्नापि ज्ञायते सूरिसंसदि। इत्थं व्यवहारेण संकेतग्रहो जायते। अतएव यदा अनन्विते पदार्थे संकेतग्रहो न जायते तर्हि केवलम् अनन्वितस्य पदार्थस्य उपस्थितिरपि न स्यात्। इत्थम् अन्वितानामेव पदार्थानाम् अभिधानात् अभिधाशक्त्या बोधनात् वा अन्विताभिधानवादः इति सिद्धान्तः उचितः। इदानीं कुमारिलभट्टः कः वर्तते? भवतां समेषां पुरस्तात् कुमारिलभट्टस्य संक्षिप्तः परिचयः उपस्थाप्यते। कुमारिलभट्टो नाम महान् मीमांसकः आसीत्। तस्य मतं प्रायः तौतातिकं मतम् इति नाम्नापि ज्ञायते। तौतातिकम् इति पदेन कुमारिलभट्टः एव गृह्यते। एतदर्थम् अत्यन्तं प्रथितम् एकम् उपाख्यानं वर्तते। यदा एकस्मिन् दिने कुमारिलभट्टः स्वशिष्यान् अध्यापयन्नासीत् तदा केनापि शिष्येण तत्पुरः एकः जटिलः पाठः उत्थापितः, यस्यार्थावबोधः कुमारिलभट्टेन त्वरितं न कृतः स्वमनसि। स्वः ग्रन्थम् आलोड्य पाठान् युष्मान् अवबोधयिष्यामि इत्युक्त्वा कुमारिलभट्टेन मध्ये एव पाठः तदानीन्तनः स्थगितः। तत्रैव कुमारिलभट्टस्य प्रियः शिष्यः प्रभाकरोऽपि उपस्थितः आसीत्। यदा गुरुः कुमारिलभट्टः कार्यान्तरे व्यावृतः आसीत् तदा सः शनकैः गुरुप्रकोष्ठं गत्वा तं ग्रन्थं पश्यति। तदा सः ग्रन्थगतां जटिलतां दूरयति। पूर्वं पाठे लिखितमासीत् अत्रापि नोक्तं तत्रापि नोक्तम् इति पौनरुक्त्यम्, अर्थात् पुनरुक्तिर्नाम एकस्य पदस्य वारद्वयं कथनं, किन्तु यत् कथनम् अत्रापि न कथितं स्यात् तत्रापि न कथितं स्यात् तत् कथं पौनरुक्त्यं भवितुमर्हति इति विचिन्त्य प्रभाकरः पाठं संशोधयति। अत्र तु न उक्तं तत्र अपि न उक्तम् इति पौनरुक्त्यम्, अर्थात् यत् कथनम् अत्र तु पदेन जातं वर्तते तदेव कथनं तत्र अपि पदेन जातम् इत्यस्मात् कारणात् पौनरुक्त्यम्। कुमारिलभट्टः यदा कालान्तरेण आगामिनि दिवसे शिष्यान् अध्यापयितुं ग्रन्थस्य विलोकनाय स्वप्रकोष्ठम् आगच्छति तदा तेन तत्रस्थं स्थलं केनापि संशोधितं दृष्टम्। नान्यः प्रभाकरादृते कोऽपि इत्थं कर्तुं प्रभवति इति प्रसन्नमनसा मध्ये सभं प्रभाकराय गुरुः इत्युपाधिः प्रदत्तः। प्रभाकरस्य तु इति पदेन तेन काचित् शिक्षा अवाप्ता। अतः तु तातः शिक्षको यस्य सः तु तातः तस्येदं तौतातिकम् इति रूपेण कुमारिलभट्टस्य मतं तौतातिकं मतम् इति मन्यते। इदानीं भवतां समीक्षां पुरस्तात् प्रभाकरस्यापि संक्षिप्तः परिचयः उपस्थाप्यते। कुमारिलभट्टस्य प्रियशिष्योऽयम् आसीत् प्रभाकरः। अयमपि महान् मीमांसकः आसीत्। गुरुणा दत्तेन गुरुः इत्युपाधिना विभूषितस्य तस्य प्रभाकरस्य मतं विद्वत्समज्ञायां गुरुमतत्वेन रूपेण प्रसिद्धम्। इत्थं भवन्तः तावत् शब्दस्य प्रकारं ज्ञातवन्तः यत् शब्दाः त्रिप्रकारकाः भवन्ति, वाचकः, लाक्षणिकः, व्यञ्जकश्च। इदानीम् अर्थानां व्यञ्जकता उपस्थाप्यते। अस्माकं काव्यशास्त्रे त्रिप्रकारकाः शब्दाः ते च वाचक लाक्षणिक व्यञ्जकाभिधाः सन्ति इति भवद्भिः पठितमेव। तदनु तेषां वाचक लाक्षणिक व्यञ्जकानां शब्दानां त्रिप्रकारकाः अर्थाः अपि भवन्ति। ते वाच्य लक्ष्य व्यङ्ग्यपदेन विभेदिष्यन्ते इत्यपि विचारः भवद्भिः अधिगतः एव। इदानीम् आचार्यो ममटो ब्रूते यत् अर्थानाम् अर्थात् वाच्य लक्ष्य व्यङ्ग्यानामपि व्यञ्जकता भवति, अर्थात् वाच्योपि व्यञ्जको भवितुमर्हति तथा लक्ष्यार्थोपि व्यञ्जको भवितुमर्हति।
एवमेव व्यङ्ग्यार्थोऽपि व्यञ्जको भवितुमर्हति। अयमेव अर्थव्यञ्जकतायाः प्रकारः भवतां समक्षम् अधुना क्रमशः उपस्थाप्यते। यद्यपि भवन्तः अर्थव्यञ्जकतायाः समग्ररूपेण विवेचनम् अस्य ग्रन्थस्य तृतीयोल्लासे पठिष्यन्ति। अत्र अर्थानां प्रकारो विवेचनीयः आसीत्। स च प्रकारः उक्तोऽपि ममटेन यत् अर्थः वाच्यलक्ष्यव्यङ्ग्यभेदेन त्रिधा, किन्तु एतदर्थप्रकारात् भिन्नतया अन्योऽपि अर्थप्रकारो वर्तते, यो हि अर्थव्यञ्जकता किं वा आर्थिव्यञ्जना। अतः एतस्याः अपि आर्थिव्यञ्जनायाः अर्थव्यञ्जकतायाः वा स्वरूपं भवताम् उपस्थाप्यते। सर्वेषां प्रायसोऽर्थानां व्यञ्जकत्वमपि इष्यते इति मम्मटः वदति अर्थव्यञ्जकता सन्दर्भे। सर्वेषां वाच्यलक्ष्यव्यङ्ग्यरूपाणाम् अर्थानां प्रायशः व्यञ्जकत्वम् अपि इष्यते तिष्ठति इत्यर्थः। इदानीं मम्मटानुसारेण क्रमशः वाच्यार्थव्यञ्जकता, लक्ष्यार्थव्यञ्जकता, व्यङ्ग्यार्थव्यञ्जकता च उपस्थाप्यन्ते। तत्र वाच्यार्थस्य व्यञ्जकता सर्वप्रथमं मया भवतां पुरस्तात् उपस्थाप्यते उदाहरणरूपेण। मातर्गृहोपकरणम् अद्य नास्तीति खलु साधितं त्वया, तद्भण किं करणीयम् एवमेव न वासरः स्थायी। अन्वयः एतस्य भवद्भिः दृश्यतां। मातः अद्य गृहोपकरणं नास्ति इति त्वया साधितं, तद्भण किं करणीयम् एवमेव वासरः न स्थायी। एतस्य श्लोकस्य व्याख्या उपस्थाप्यते। मातः, हे मातः, सम्बोधनपदमिदम्। अद्य प्रवर्तमानदिने गृहोपकरणं, गृहस्य उपकरणं, शाकादिसामग्री नास्ति, न वर्तते। त्वया भवत्या साधितं कथितम् एव पूर्वम्। तस्मात् कारणात् गृहोपकरणस्य समाप्तित्वात् भण कथय किम् आचरणीयं, किं करणीयं, यतो हि एवमेव अर्थात् अमुना प्रकारेणैव वासरः दिनमिदं स्थायी न भविष्यति। उपर्युक्तस्य आशयस्य अवबोधनात् नायिकायाः स्वैरविहारार्थं गमनेच्छा विद्यते। इदं हि व्यङ्ग्यं वाच्यार्थो नास्ति, प्रत्युत वाच्यार्थज्ञानानन्तरमेव विद्यते। अयम् अपरार्थो व्यङ्ग्यभूतः। काव्यप्रकाशस्य सुधासागर नाम्नी एका प्रसिद्धा टीका वर्तते। अस्यां टीकायाम् अस्य श्लोकस्य अन्तर्वर्तिनः प्रत्येकं पदस्य व्यञ्जकता साधिता दर्शिता च वर्तते। पद्ये मातः इति यत् पदं वर्तते तस्मात् आदेशयोग्यत्वम् अनलङ्घनीयाज्ञात्वं च ध्वन्यते। गृहे इत्यनेन आवश्यकता, उपकरणम् इत्यनेन अन्यथा सिद्धिपरिहारः। एकस्य इन्धनादेः असत्वे तु प्रतिवेशनी सकाशात् ग्रहणसम्भवः। अद्य इत्यनेन अद्यैव सम्पाद्यत्वं द्योत्यते। साधितम् इत्यनेन सत्त्वशङ्काराहित्वं ध्वन्यते। तत् इत्यनेन हेत्वर्थकेन अवश्य वक्तव्यं। भण इत्यनेन स्वप्रेरणम् एवमेव इत्यनेन दिवसावसाने त्वत्प्रेरणयापि कुलाङ्गनया मया न गन्तव्यम् इति द्योत्यते। इत्थं पद्यस्य अस्य प्रत्येकस्मिन् पदे व्यञ्जकता साधिता वर्तते। अतः प्रस्तुते पद्ये वाच्यार्थः अन्यः सामान्यश्च, किन्तु वाच्यार्थद्वारा निर्गतः अन्यार्थः व्यङ्ग्यार्थः एव। अस्मिन् व्यङ्ग्यार्थे एव चमत्कारित्वं वर्तते। अर्थानां व्यञ्जकत्वविषये इदम् अवधेयं यत् इयम् अर्थव्यञ्जकता केवलम् अर्थमहिम्ना जायते। यत्र शब्दस्य प्राधान्यं न भवति, अर्थात् यत्र यदि तादृशार्थबोधनाय शब्दस्य परिवर्तनमपि क्रियते तथापि तादृशार्थोपस्थितिः भविष्यति। एतेन सिद्ध्यति यत् शब्दस्य तत्र प्राधान्यं नास्ति। यतो हि यदि अत्र शब्दस्य प्राधान्यम् अभविष्यत् तर्हि तादृशेन शब्देनैव तादृशार्थोपस्थितिः अभविष्यत्, किन्तु तथा नास्ति। यतो हि शब्दपरिवर्तनेपि तादृशार्थोपस्थितिः जायते। अतः नात्र शाब्दी व्यञ्जना प्रत्युत आर्थी व्यञ्जना इत्ययं विवेकः शाब्दी व्यञ्जना आर्थी व्यञ्जना मध्ये वर्तते। इत्थं वाच्यार्थ व्यञ्जकतां प्रतिपाद्य क्रमप्राप्तम् इदानीं लक्ष्यव्यञ्जकता प्रतिपाद्यते भवतां समेषां पुरस्तात्। ममटो वक्ति साधयन्ती सखी सुभगं क्षणे क्षणे दूनासि मत्कृते सद्भाव स्नेह करणीय सदृशकं तावत् विरचितं त्वया। प्रियानुनयार्थं प्रेषिता तमुपभुज्य उपागतां दूतीं प्रति नायिकायाः उक्तिरियं वर्तते। हे सखी, त्वया मत्कृते सुभगं साधितम्। अतः हे सखी, मम कृते सुभगं साधयन्ती त्वं साम्प्रतं दूनासि। अतः सद्भाव स्नेह करणीयक सदृशं त्वया साधु विरचितं वर्तते। अर्थात् त्वया मत् प्रसन्नतायै यद्यत् करणीयमासीत् सद्भाव स्नेहवशात्
तत्त्वतया आचरितं साम्प्रतं तु मत्कार्यं सम्पादयन्ति त्वम् अतीव दूनासि। अत्र लक्ष्यं किं व्यङ्ग्यं च किम् इत्याकाङ्क्षायां तद्विभागः क्रियते भवतां समेषां पुरस्तात् येन भवन्तो द्वयोः अन्तरं ज्ञातुं प्रभवेयुः। अत्र प्रत्यक्ष वीक्षित क्षमतादि चिह्नानुमित निज प्रियोपभोगत्वात् मिश्रत्वरूपस्य मुख्यार्थस्य बाध प्रतिसन्धानात् सदृशपदेन विसदृशं लक्ष्यते। तच्च मत्प्रिय रमणेन शत्रुत्व आचरण रूपं मत्कृते इत्यस्य लक्षणया स्वकृते इति दूनासि इत्यस्य हृष्टासि। अत्र मुख्यार्थ लक्ष्यार्थयोः मित्रत्व शत्रुत्वयोः वैपरीत्यं सम्बन्धः अत्रापकारिण्यां बाधाभावात् मुख्यार्थः श्रोत्रा प्रत्येतुं न शक्यते इति सद्भाव स्नेह करणीय विसदृशं मत्प्रिय रमणेन शत्रुत्वाचरण रूपं विरचितम् इति मुख्य विपरीतं लक्ष्यते। तेन च कामुक विषयक सापराधत्व प्रकाशनं व्यङ्ग्यं वर्तते। इदं हि व्यङ्ग्यं कामुक विषयक सापराधत्व रूपं वाच्यार्थात् भिन्नं वर्तते। इदानीं व्यङ्ग्यार्थस्यापि व्यञ्जकता भवति, तस्याः व्यङ्ग्यार्थ व्यञ्जकतायाः अपि उदाहरणं भवतां पुरस्तात् उपस्थाप्यते। पश्य निश्चल निस्पन्दा विसिनीपत्रे राजते बलाका निर्मल मरकत भाजन परिस्थिता शंख सूक्तिरिव। उपनायकं प्रति कस्याचित् नायिकायाः उक्तिरियं केनापि नायकेन स्वनायिकायै नियते समये मिलितुं समयः दत्तः आसीत्, किन्तु सः कार्यान्तर सम्पादने व्यग्रत्वात् तत्र न गतवान्। नायिकायै मिथ्यावचनं प्रोक्तं यदहं तत्र गतवान्। यद्यपि नायिका संयोगेन किञ्चित् विलम्बेन संकेतस्थानं गतवती आसीत्, किन्तु नायकागमनरूपं चिह्नं किमपि न प्राप्तवती सा तत्र। अतः नायिका तं दृष्टं मिथ्यावादिनं नायकं तं देशं नीत्वा यद् अधिक्षिपति तदेव सुन्दरं वर्णनम् अत्र प्रस्तुतपद्ये वर्तते। विसिनी कमलिनी तस्याः पर्णे पत्रे बलाका पक्षिविशेषो बकपङ्क्तिर्वा राजते शोभते। त्वं पश्य समिहित सूचनाय विसिनष्टि निश्चला चासौ निस्पन्दा चेति निश्चल निस्पन्दा। निश्चल निस्पन्देति पदे पुनरुक्ति संभावना यद्यपि आपाततः प्रतीयते, किन्तु तत्परिहारोऽपि वर्तते। स च परिहारः उपस्थाप्यते। चलनं नाम शरीरक्रिया, सा च स्थानान्तर प्रापिका वर्तते। स्पन्दस्तु अवयवक्रिया, स्थानान्तर अप्रापिका स्पदि किञ्चित् चलने धातुत्वात्। एवं विध व्याख्यानकरणेन नास्त्यत्र पुनरुक्ति संभावना। सा बलाका का इव राजते इत्याशंकायां मम्मटः आह। निर्मलं स्वच्छं यत् मरकतस्य नीलमणेः भाजनं पात्रं तत्र परिस्थिता विद्यमाना शंखसूक्तिरिव। इदानीं पद्यस्मिन् विद्यमानं प्रथमं व्यङ्ग्यं दर्शयति। निस्पन्दत्वेन वाच्येन आश्वस्तत्वं विस्त्रब्धत्वम् अभीतत्वं वा व्यङ्ग्यम्। अर्थात् सा बलाका एवं विधा तिष्ठति यत् तस्याः शरीरावयवेपि किञ्चित् स्फुरणं न जायते, अतः तदर्थं तत्र किमपि भयं नास्ति। इदानीम् एतस्य व्यङ्ग्यस्य व्यञ्जकत्वं दर्शयति। तेन उक्तव्यङ्ग्येन जनरहितत्वं निर्जनत्वम् इति व्यङ्ग्यम्, अथवा निस्पन्दत्वेन आश्वस्तत्वं तेन च जनागमनाभावः। अतो न त्वम् अत्र आगतः मिथ्या वदसीति कयाचित् कञ्चित् प्रति उच्यते। इत्थं भवन्तः काव्यप्रकाशस्य द्वितीयोल्लासस्य कतिपयं काव्यशास्त्रीयांशं पठितवन्तः। सर्वप्रथमं मम्मटेन स्वकाव्यलक्षणे तद्दोषौ शब्दार्थौ सगुणावलङ्कृति पुनः क्वापि इत्यत्र यत् शब्दार्थौ पदम् उपस्थापितम् आसीत् तत्पदम् आसीत् विशेष्यम्। एतस्य विशेष्यस्य स्पष्टीकरणं मम्मटः प्रस्तौति काव्यप्रकाशस्य द्वितीयोल्लासे। अर्थात् यावत्पर्यन्तं शब्दः न ज्ञायते, अर्थः न ज्ञायते, तावत्पर्यन्तं गुणालङ्काराणामपि ज्ञानं भवितुं नार्हति। यतोहि गुणः दोषः अलङ्कारः च वर्तते, इमे सर्वेपि तावत् शब्दे भवन्ति, अर्थे भवन्ति। अतः सर्वप्रथमं शब्दार्थौ एव विवेचनीयौ स्तः। एतदर्थं मम्मटः सर्वप्रथमं काव्यप्रकाशस्य द्वितीयोल्लासस्य प्रारम्भे एव शब्दस्य स्वरूपं निरूपयति। शब्दः त्रिविधो भवति, मम्मटः व्याख्याति।
वाचकः शब्दः, लाक्षणिकः शब्दः, व्यञ्जकः शब्दश्च स्याद् वाचको लाक्षणिकः शब्दोऽत्र व्यञ्जकस्त्रिधा इति कथयित्वा। अतः इमे ये शब्दाः वर्तन्ते त्रिप्रकाराः, एतेषां त्रिप्रकाराणां शब्दानाम् अर्थोऽपि त्रिविधः भवति। अर्थात वाच्यः, लक्ष्यः, व्यङ्ग्यश्च। वाचकः यः शब्दः वर्तते तस्य वाचक शब्दस्य अर्थः वाच्यः कथ्यते। लाक्षणिकः यः शब्दः वर्तते तस्य लाक्षणिक शब्दस्य अर्थः लक्ष्यो कथ्यते। व्यञ्जकः यः शब्दः वर्तते तस्य व्यञ्जक शब्दस्य अर्थः व्यङ्ग्यः कथ्यते। पुनश्च मीमांसकानां मते तात्पर्यार्थोऽपि भवति। तत् अयं तात्पर्यार्थः कथं भवति इति ज्ञानाय भवन्तः कुमारिलभट्टस्य प्रथितं सिद्धान्तम् अभिहितान्वयवादं पठितवन्तः। अभिहितान्वयवादे बहूनि पदानि व्याख्यासापेक्षाणि आसन्, यथा आकांक्षा, योग्यता, सन्निधि। एतेषां त्रयाणां पदानां भवन्तः व्याख्यानमपि श्रुतवन्तः, ज्ञातवन्तश्च। का नाम आकांक्षा? श्रोतृजिज्ञासा रूपा आकांक्षा भवति। पुनश्च योग्यतानां पदार्थानां परस्पर संबंधे बाधा भावो नाम योग्यता, आसक्ति, बुद्धि अविच्छेदः। अविच्छेदः नाम क्रमिकता, अक्रमिकता। यत्र अक्रमिकता न भवति पदानां श्रवणे तत् सन्निधिः भवति। तर्हि भवन्तः अभिहितान्वयवादं ज्ञातवन्तः। अभिहितान्वयवाद ज्ञानानन्तरं भवन्तः कुमारिलभट्टस्य यः प्रियशिष्यः वर्तते प्रभाकरः, तस्य प्रभाकरस्य मतम् अन्विताभिधानवादं ज्ञातवन्तः। अर्थप्रकाराः वर्तन्ते वाच्य, लक्ष्य, व्यङ्ग्यरूपाः। तेषाम् अपि अर्थप्रकाराणां व्यञ्जकता भवति इति मम्मटः साधयति। भवन्तोऽपि त्रिभिः उदाहरणैः पठितवन्तः। अर्थात् यः वाच्यार्थः भवति तस्मिन् वाच्यार्थेऽपि व्यञ्जकता भवति। सा व्यञ्जकता कथं भवति एतदर्थं भवन्तः उदाहरणं पठितवन्तः। मातर्गृहोपकरणमद्य नास्तीति खलु साधितं त्वया, तद्भण किं करणीयम् एवमेव न वासरस्थायि। अत्र स्वैरविहारार्थिनी व्यज्यते। अत्र स्वैरविहारार्थिनी स्व उपनायकं संभोक्तुं तावत् बहिर्गन्तुकामा वर्तते। अतः स्वैरविहारेच्छा तस्याः नायिकायाः व्यज्यते। इयं हि इच्छा वाच्यार्थरूपा नास्ति, प्रत्युत व्यङ्ग्यार्थरूपा एव वर्तते। पुनश्च भवन्तः लक्ष्यार्थेऽपि व्यञ्जकता भवति, अर्थात् लक्ष्यार्थोऽपि व्यञ्जको भवति। कथं व्यञ्जको भवति इत्यपि उदाहरणं भवन्तः पठितवन्तः एव। यत् साधयन्ति सखी सुभगं क्षणे क्षणे दूनासि मत्कृते, सद्भाव स्नेह करणीयक सदृशं या तावत् विरचितं त्वया। अत्र मत्प्रियं रमन्त्या त्वया शत्रुत्वम् आचरितम् इति तावत् व्यङ्ग्यं वर्तते। यतो हि सा नायिका गच्छति स्वसख्याः कार्यं साधयितुं, किन्तु तत्र विपरीतं तावत् कार्यं करोति। पुनश्च भवन्तः व्यञ्जकार्थस्यापि व्यञ्जकतां पठितवन्तः। पश्य निश्चल निस्पन्दा विशिनिपत्रे राजते बलाका, निर्मल मरकत भाजन परिस्थिता शंख सुक्तिरिव। अत्र त्वं न संकेतस्थानम् आगतः आसीत् इति अथवा त्वं मिथ्या वदसि इति कथनं तावत् व्यङ्ग्यभूतं वर्तते। इदं हि व्यङ्ग्यभूतकथनं वाच्यार्थ भिन्नं वर्तते। एतेषां विवरणेन प्रस्तूयमान पाठोऽयं तावत् समाप्तिं गच्छति। नमस्कारः।